जय श्रीमन्नारायण। उत्तर अमेरिकायां अर्कन्सा नगरे बेंटनविल क्षेत्रे स्थित श्री रामानुजदास श्रीमन् वेणुगोपाल महोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। सप्तमोऽध्यायः ज्ञानविज्ञानयोगः तृतीयः श्लोकः। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः ॐ। गीताचार्यः श्रीकृष्णपरमात्मा सार्जुनम् अस्मान् सर्वान् ज्ञानविज्ञानयोगं शिक्षयति। परमात्मा वदति, अर्जुन, इदानीं यत् ज्ञानविज्ञानम् अहं त्वाम् उपदेष्टुमस्मि तत् सामान्यतया सर्वेभ्यः उपदिष्टं न भवति। एतत्तु असाधारणम् अतिविशिष्टं च अस्ति। अर्जुन, अतः श्रद्धया शृणु। अर्जुन, सहस्रेषु मनुष्येषु कश्चिदेव आत्मज्ञानं प्राप्तुं योगाभ्यासं कुर्वन्ति, तथा कश्चिदेव आत्मज्ञानस्य प्राप्तिपर्यन्तम् अभ्यासं कुर्वन्ति। एवम् आत्मज्ञानं प्राप्तुम् अभ्यासं कुर्वन्तः सहस्रेषु मनुष्येषु एकः एव मां ज्ञातुं प्रयत्नं करोति। एवं मां ज्ञातुं प्रयत्नं कुर्वन्तः सहस्रेषु मनुष्येषु एकः एव मां ज्ञास्यति। अर्जुन, इदानीम् अहम् एवंविध दुर्लभ असाधारण तथा विशिष्टज्ञानविज्ञानम् उपदिशामि। एवं श्रीकृष्णपरमात्मा अर्जुनसमेतम् अस्मान् सर्वान् विशिष्टज्ञानविज्ञानम् इदानीम् उपदिशति। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। इदानीं वयं कियत् भाग्यवन्तः इति अत्र अवगच्छामः। अस्मिन् जगति कोटिशः जीवाः सन्ति। तेषु कोटिजीवानां मध्ये मनुष्याः तु स्वल्पाः एव भवन्ति। तेषां स्वल्पमनुष्याणां मध्ये स्वल्पाः एव सनातनधर्म आचरणकुटुम्बेषु जनयन्ति। तेषां सनातनधर्मपरिवाराणां मध्ये केचन एव भगवद्गीतां जानन्ति पठन्ति च। तेषु अपि केचन एव भगवद्गीतायाः अर्थम् अवगच्छन्ति, तथा भगवद्गीतायाः सारांशं यत् अस्मद्हिताय सन्ति तम् अपि जानन्ति। भगवद्गीतायाः अष्टसारांशान् ये जानन्ति तेषु अपि केचन एव भो श्रीमन्नारायण करिष्ये वचनं तव इति भगवन्तम् एव प्रतिज्ञां कुर्वन्ति। एवं वयं सर्वे अतिसौभाग्यशालिनः, यतः वयं प्रतिदिनं भगवद्गीतायाः अष्टसारांशान् जानन्तः भो श्रीमन्नारायण करिष्ये वचनं तव इति प्रतिज्ञां कर्तुम् अवसरं प्राप्तवन्तः। एवम् अस्मभ्यं प्राप्तम् एवंविध अदृष्ट अवकाशम् उत अवसरम् उत्तमतया उपयोगं कुर्मः। वयं प्रतिदिनम् एतस्य अवसरस्य प्रशंसां कुर्वन्तः अस्माकं यज्ञं भावनापूर्वकं
दृढ़तया च निरन्तरं कर्तुं प्रयत्नशीलाः भवामः। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। श्रीमद्भगवद्गीतायाः सारांशः अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः अष्टादशे अध्याये पञ्चषष्टिश्लोकात् सप्ततिश्लोकेषु अष्टविषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् अष्टविषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्, करिष्ये वचनं तव, इत्युक्ते हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा, तपः, यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि, मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं, मा शुच, अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः, भो श्रीमन्नारायण, करिष्ये वचनं तव। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। ॐ। मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। श्रीमन्नारायण।
करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। जय श्रीमन्नारायण। सर्वेभ्यः भक्तेभ्यः एका प्रार्थना। अस्माकं जीवने वयं सदा सपदि प्रतिफलम् इच्छेम। तदर्थम् एकं निमेषं वा दत्त्वा वयं नारायणास्त्रं पठेम। नारायणास्त्रं प्राप्तुम् अन्तर्जाले www.narayanastram.org गत्वा तत्र पञ्चिकायां स्वनाम एवम् ईमेल् सङ्केतं यच्छति चेत् तत्र नारायणास्त्रं पुस्तकरूपेण अर्थात् PDF रूपेण मिलति। तस्मिन् एकः रामायणश्लोकः, गीताश्लोकः एवं विष्णोर्नाम च सन्ति। एतत् त्रयमपि मिलित्वा नारायणास्त्रं कथ्यते। प्रत्येकः श्लोकत्रयाणां विविधसंयोगं प्राप्नोति। यदा प्रत्येकः नारायणास्त्रश्लोकं 24,000 भक्तैः सह पठति अथवा शृणोति तदा सम्पूर्णं रामायणपारायणस्य एकमण्डलं, श्रीमद्भगवद्गीतापारायणस्य 33 मण्डलं, श्रीविष्णुसहस्रनामस्तोत्रस्य 24 च समापनं भवेत्। प्रतिदिनं यदि एवं क्रियते तर्हि अद्भुत एवं विशेषपरिणामः भवति। अतः भवन्तः एवं भवतः कुटुम्बजनाः अपि सपदि नारायणास्त्रं प्राप्नुवन्तु इति प्रार्थये। जय श्रीमन्नारायण।